हरे कृष्ण। श्रीकृष्णाय परब्रह्मणे नमः। नारायण अखिल गुरो भगवन्नमस्ते। दशकम् 80। सत्राजितस्त्वमथ लुब्धवदर्कलब्धं दिव्यं स्यमन्तकमणिं भगवन्नयाचिः। तत्कारणं बहुविधं मम भाति नूनं तस्यात्मजां त्वयि रतां छलतो विवोढुम्। अदत्तं तं तुभ्यं मणिवरमनेनाल्पमनसा प्रसेनस्तद्भ्राता गलभुवि वहन् प्राप मृगयाम्। अहन्नेनं सिंहो मणिमहसि मांसभ्रमवशात् कपीन्द्रस्तं हत्वां मणिमपि च बालाय ददिवान्। शशंसुः सत्राजिद्गिरमनु जनास्त्वां मणिहरं जनानां पीयूषं भवति गुणिनां दोषकणिका। ततः सर्वज्ञोऽपि स्वजनसहितो मार्गणपरः प्रसेनं तं दृष्ट्वा हरिमपि गतो भूकपि गुहां। भवन्तमवितर्कयन्नतिवया स्वयं जाम्बवान् मुकुन्द शरणं हि मां क इह रोद्धुमित्यालपन्। विभो रघुपते हरे जय जयेत्यलं मुष्टिभिः चिरं तव समर्चनं व्यधितभक्तचूडामणिः। बुद्ध्वाथ तेन दत्तां नवरमणिं वरमणिं च परिगृह्णन् अनुगृह्णन् मुमागाः सपदि च सत्राजिते मणिं प्रादाः। तदनु स खलु व्रीडालोलो विलोल विलोचनां दुहितरमहो धीमान् भामां गिरैव परार्पिताम्। अधितमणिना तुभ्यं लभ्यं समेत्य भवानपि प्रमुदितमनास्तस्यैवादान्मणिं गहनाशयः। व्रीडाकुलां रमयति त्वयि सत्यभामां कौन्तेयदाह कथयाथ कुरून् प्रयाते। हि गान्धिनेय कृतवर्म गिरा निपात्य सत्राजितं शतधनुर्मणिमा जहारा। शोकात् कुरूनुपगतामवलोक्य कान्तां हत्वा धृतं शतधनुं समहर्षयस्तां। रत्ने सशङ्क इव मैथिलगेहमेत्य रामो गदां समशिशिक्षितधार्तराष्ट्रम्। अक्रूर एष भगवन् भवदिच्छयैव सत्राजितः कुचरितस्य युयोज हिंसाम्। अक्रूरतो मणिमनाहृतवान् पुनस्त्वं तस्यैव भूतिमुपधातुमिति ब्रुवन्ति। भक्तस्त्वयि स्थिरतरः स हि गान्धिनेयः तस्यैव का पथमधिः कथमीश जाता। विज्ञानवान् प्रशमवानहमित्युदीर्णं गर्वं ध्रुवं शमयितुं भवता कृतैव। यातं भयेन कृतवर्मयुतं पुनस्तमाहूय तद्विनिहितं च मणिं प्रकाश्य तत्रैव सुव्रतधरे विनिधाय तुष्यन् भामा कुचान्तरशयः पवनेशपायाः। श्रीकृष्णाय परब्रह्मणे नमः। नारायण अखिल गुरो भगवन्नमस्ते।